श्रीगणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षा। हरिः ॐ। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंशस्तनूभिः, व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं, ऋतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम्। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्, नादः सन्धानं, संहिता सन्धिः। सैषा गणेशविद्या गणकऋषिः निःसृद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये
नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षम् अशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदं यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप् छन्दस्तु विघ्नेषु देवता परिकीर्तिता
गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम् रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूर्णं सकलभयहरं विघ्नराजं नमामि। अथ कवचम् गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणश्यामुमाशुतः नैररित्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पुत्रपौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा पठेतु वा भक्तिमान् नरः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः
कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपाम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदां पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। अथ श्री गणपति मंगलमालिका स्तोत्रम्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु। अथ श्री गणपत्यथर्वशीर्षम्।
हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणां रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय
श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षम् अशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ। भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेत् गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेषु देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः।
ध्यानम् रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूर्णं सकलभयहरं विघ्नराजं नमामि। अथ कवचम् गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमाशुतः नैररित्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पुत्रपौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा पठेतु वा भक्तिमान् नरः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे
पूजयित्वा गणाधिपाम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदाम् पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। अथ श्री गणपति मंगलमालिका स्तोत्रम्। श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मङ्गलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मङ्गलम्। लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम्। पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मङ्गलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मङ्गलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मङ्गलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मङ्गलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मङ्गलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय भालचन्द्राय श्रीगणेशाय मङ्गलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मङ्गलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मङ्गलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मङ्गलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः
स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं हितं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणां रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं यो धीते स ब्रह्मभूयाय कल्पते
स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवसकृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षम् अशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति हि। त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहेश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेद्गणनायकं न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित् तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः त्रिष्टुप्छन्दस्तु विघ्नेषु देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम् रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं
पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूर्णं सकलभयहरं विघ्नराजं नमामि। अथ कवचम्। गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणश्यामुमाशुतः नैररित्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पुत्रपौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा पठेत् वा भक्तिमान् नरः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभं
यो धारयेन्महेशानि न विघ्नैः अभिभूयते। गणेशहृदयं नाम कवचं सर्वसिद्धिदां। पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता। न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित्। दातव्यं भक्तियुक्ताय गुरुदेवपराय च। अथ श्री गणपति मंगलमालिका स्तोत्रम्। श्रीकंठ प्रेमपुत्राय गौरी वामांगवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मंगलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मंगलम्। लंबोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मंगलम्। पंचहस्ताय वन्द्याय पाशांकुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मंगलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मंगलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मंगलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मंगलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मंगलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मंगलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मंगलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय भालचन्द्राय श्रीगणेशाय मंगलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मंगलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मंगलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मंगलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मंगलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मंगलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मंगलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु। अथ श्री गणपत्यथर्वशीर्षम्। हरिः ॐ। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः।
स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्याम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणां रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदथर्वशीर्षं यो धीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते
स पञ्चमहापापात् प्रमुच्यते। सायमधियानो दिवस्कृतं पापं नाशयति, प्रातरधियानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानो पापः अपापो भवति, सर्वत्राधीयानोपविघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षम् अशिष्याय न देयम्, यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत्। अनेन गणपतिमभिषिञ्चति स वाग्मी भवति। चतुर्थ्यामनश्नं जपति स विद्यावान् भवति। इत्यथर्वणवाक्यम्। ब्रह्माद्यावर्णं विद्यान् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साध्यसमिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते, महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति, स सर्वविद्भवति य एवं वेद। इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। अथ श्री एकाक्षर गणपति कवचम्। नमस्तस्मै गणेशाय सर्वविघ्नविनाशिने, कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि। पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः। इदानीं श्रोत्रिमिच्छामि कवचं यत्प्रकाशितम्। एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैतद्विधिवद्देव, यदि ते वल्लभास्म्यहम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि, नाख्येयमपि ते ध्रुवम्। एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदाम्, यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति। त्रिकालमेककालं वा ये पठन्ति सदा नराः, तेषां क्वापि भयं नास्ति। संग्रामे संकटे गिरौ भूतवेतालरक्षोभिर्ग्रहैश्चापि न बाध्यते। इदं कवचमज्ञात्वा यो जपेत् गणनायकम्, न च सिद्धिमाप्नोति मूढो वर्षशतैरपि। अघोरो मे यथा मन्त्रो मन्त्राणामुत्तमोत्तमः, तथेदं कवचं देवी दुर्लभं भुवि मानवैः। गोपनीयं प्रयत्नेन नाज्येयं यस्य कस्यचित्, तव प्रीत्या महेशानि कवचं कथ्यतेऽद्भुतम्। एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः, त्रिष्टुप्छन्दस्तु विघ्नेषु देवता परिकीर्तिता। गम्बीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये, सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः। ध्यानम्। रक्ताम्भोजस्वरूपं लसदरुण सरोजाधिरूढं त्रिनेत्रं, पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तं।
शक्त्या युक्तं गजास्यं पृथुतरजठरं नागयज्ञोपवीतं देवं चन्द्रार्धचूडं सकलभयहरं विघ्नराजं नमामि। अथ कवचम् गणेशो मे शिरः पातु भालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णः श्रुति मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कष्टं पातु महोत्कटः स्कन्धौ पातु गजस्कन्धो बाहु मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु महाबलः हृदयं मे गणपतिः उदरं मे महोदरः नाभिं गम्भीरहृदयः पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरू मे पातु कौमारं जानुनी च गणाधिपः जङ्घे गजप्रदः पातु गुल्फौ मे धूर्जटिप्रियः चरणौ दुर्जयः पातुर्साङ्गं गणनायकः आमोदो मेऽग्रतः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विघ्नधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणश्यामुमाशुतः नैररित्यां सर्वविघ्नेशः पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशः ईशान्यामीशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवाहनः दिवा गोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडः सन्ध्योः सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रहभूतपिशाचेभ्यः पातु नित्यं गजाननः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयां धर्मचतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनं धान्यं गृहं दारान् पुत्रपौत्रान् सखींस्तथा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपठेन्नियतः शुचिः एककालं द्विकालं वा पठेत्वा भक्तिमान् नरः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते नित्यं सुदुर्लभमनोरथं तं तं प्राप्नोति सकलं षड्मासान्नात्र संशयः मोहनस्तम्भनाकर्ष मारणोच्चाटनं वशं स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरं देवं ग्रहपीडानिवारणं सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणं धृत्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमं न वाच्यते स विघ्नौघैः कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकबाहो शिरः कण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैः अभिभूयते गणेशहृदयं नाम
कवचं सर्वसिद्धिदां पठेद्वा पाठयेद्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च। अथ श्री गणपति मंगलमालिका स्तोत्रम्। श्रीकंठ प्रेमपुत्राय गौरी वामांगवासिने द्वात्रिंशद्रूपयुक्ताय श्रीगणेशाय मंगलम्। आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभाप्राणकान्ताय श्रीगणेशाय मंगलम्। लंबोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मंगलम्। पंचहस्ताय वन्द्याय पाशांकुशधराय च श्रीमते गजकर्णाय श्रीगणेशाय मंगलम्। द्वैमातुराय बालाय हेरम्बाय महात्मने विकटायाखुवाहाय श्रीगणेशाय मंगलम्। कृष्णशृङ्गायाजिताय क्षिप्राभीष्टार्थदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मंगलम्। विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दूर्वादलसुपूज्याय श्रीगणेशाय मंगलम्। महाकायाय भीमाय महासेनाग्रजन्मने त्रिपुरारीवरोधात्रे श्रीगणेशाय मंगलम्। सिन्दूररम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मंगलम्। विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायैकदन्ताय श्रीगणेशाय मंगलम्। समस्तगणनाथाय विष्णवे धूमकेतवे त्र्यक्षाय भालचन्द्राय श्रीगणेशाय मंगलम्। चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कुब्जाय श्रीगणेशाय मंगलम्। तुण्डिने कपिलाक्षाय श्रेष्ठाय ऋणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मंगलम्। कष्टहर्त्रे द्विदेहाय भक्तेष्टजयदायिने विनायकाय विभवे श्रीगणेशाय मंगलम्। सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वटवे लोकगुरवे श्रीगणेशाय मंगलम्। श्रीचामुण्डासुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मंगलम्। श्रीचामुण्डाकृपापात्र श्रीकृष्णेन्द्रविनिर्मितां विभूतिमातृकारम्यां कल्याणैश्वर्यदायिनीं श्रीमहागणनाथस्य शुभां मंगलमालिकां यः पठेत् सततं वाणीं लक्ष्मीं सिद्धिमवाप्नुयात्। श्रीगणपति देवार्पणमस्तु।